ओम श्रीरस्तु श्रीबाला त्रिपुरसुंदर्यै नमः। श्रीललिता त्रिशतीस्तोत्ररत्नप्रारम्भः। सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकाम् समन्दहसिते क्षणाम् सशरचापपाशाङ्कुशाम् अशेषजनमोहिनी मरुणमाल्यभूषाम्बराम् जपाकुसुमभासुराम् जपविधौ स्मरेदम्बिकाम्। अगस्त्य उवाच हयग्रीवदया सिन्धो भगवन् भक्तवत्सलो त्वत्तः श्रुतमशेषेण श्रोतव्यं यद्यदस्ति तत् रहस्यनाम साहस्रमपि तत्संश्रुतं मया इतः परं च मे नास्ति श्रोतव्यमिति निश्चयः। तथापि मम चित्तस्य पर्याप्तिर्नैव जायते कास्न्यार्थमप्राप्त इव शोचत्यात्मापि मे प्रभो। किमिदं कारणं ब्रूहि ज्ञातव्यांशोऽपि वा पुनः अस्ति चेन्मामनुब्रूहि ब्रूहीत्युक्त्वा प्रणम्यतम्। सूत उवाच समाललम्बे तत्पादयुगलं कलशोद्भवः हयाननो भीतभीतः किमिदं त्विति मुञ्च मुञ्चेति तं चोक्त्वा चिन्ताक्रान्तो बभूव स चिरं विचार्य निश्चिन्वन् वक्तव्यं न ममेत्यसौ। तूष्णीं स्थितः स्मरन्नाज्ञां ललिताम्बाकृतां पुरा तं प्रणम्यैव स मुनिस्तत्पादावत्यजन् स्थितः। वर्षत्रयावधि तथा गुरुशिष्यौ तथा स्थितौ तच्छृण्वन्तश्च पश्यन्तः सर्वलोकाः सुविस्मिताः। तत्र श्रीललिता देवी कामेश्वरसमन्विता प्रादुर्भूता रहस्येवं हयग्रीवमवोचत। श्रीदेव्युवाच अश्वाननावयोः प्रीतिः शास्त्रविश्वासिने त्वयि राज्यं देयं शिरो देयं न देया षोडशाक्षरी। स्वमातृजारवद्गोप्या विद्यैषेत्यागमा जगुः ततोति गोपनीया मे सर्वपूर्तिकरी स्तुतिः। मया कामेश्वरेणापि कृत्वा सा गोपिता भृशम् मदाज्ञया वचो देव्यश्चक्रुर्नाम सहस्रकम्। आवाभ्यां कथितो मुख्यः सर्वपूर्तिकरस्तवः सर्वक्रियाणां वैकल्य पूर्तिर्यज्जपतो भवेत्। सर्वपूर्तिकरं तस्मादिदं नाम कृतं मया तद्ब्रूहि त्वमगस्त्याय पात्रभूतो न संशयः। पत्न्यस्य लोपामुद्राख्या मामुपास्तेति भक्तितः अयं च नितरां भक्तस्तस्मादस्य वदस्व तत्। अमुञ्चमानस्त्वत्पादौ वर्षत्रयमसौ स्थितः एतज्ज्ञातुमतो भक्त्या इदमेव निदर्शनम्। चित्तपर्याप्तिरेतस्य नान्यथा सम्भविष्यति सर्वपूर्तिकरं तस्मादनुज्ञातो मया वद। सूत उवाच इत्युक्त्वान्तर्दधाबम्बा कामेश्वरसमन्विता अथोत्थाप्य हयग्रीवः पाणिभ्यां कुम्भसम्भवम् संस्थाप्य निकटे वाचमुवाच भृशविस्मितः। श्रीहयग्रीव उवाच
कृतार्थोऽसि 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 घटोद्भव त्वत्समो ललिता भक्तो नास्ति नास्ति जगत्त्रये येनागत्य स्वयं देवी तव वक्तव्यमन्वशात् सच्छिष्येण त्वयाहञ्च दृष्टवानस्मि तां शिवाम् यतन्ते यद्दर्शनाय ब्रह्मविष्णुईशपूर्वकाः अतः परं ते वक्ष्यामि सर्वपूर्तिकरं स्तवम् यस्य स्मरणमात्रेण पर्याप्तिस्ते भवेद्हृदि रहस्यनाम सहस्रादतिगुह्यतमं मुने आवश्यकं ततो ह्येतल्ललितां समुपासितं तदहं ते प्रवक्ष्यामि ललिताम्बानुशासनात् श्रीमत्पञ्चदशाक्षर्याः कादिवर्णक्रमान्मुने पृथग्विंशतिनामानि कथितानि घटोद्भवो आहत्य नाम्नां दृशति सर्वसम्पूर्तिकारिणी रहस्यातिरहस्यैषा गोपनीया प्रयत्नतः तां शृणुष्व महाभागा सावधानेन चेतसा केवलं नाम बुद्धिस्ते न कार्या तेषु कुम्भज मन्त्रात्मकत्वमेतेषां नाम्नां नामात्मतापि च तस्मादेकाग्रमनसा श्रोतव्यं भवता मुने सूत उवाच इत्युक्त्वा तु हयग्रीवः प्रोचे नाम शतत्रयम् ॐ अस्य श्रीललितात्रिशती स्तोत्रमाला मन्त्रस्य भगवान् हयग्रीव ऋषिः अनुष्टुप् छन्दः श्रीललिता महेश्वरी देवता ऐं कये ईलह्रीं बीजं सौः सकलह्रीं शक्तिः क्लीं हसकहलह्रीं कीलकं मम चतुर्विधपुरुषार्थसिद्ध्यर्थे जपे विनियोगः ऐं इत्यादिभिः अङ्गन्यासकरन्यासाः कार्या ध्यानम् अतिमधुरचापहस्तामपरिमितामोदबाण सौभाग्याम् अरुणामतिशयकरुणामभिनवकुलसुन्दरीं वन्दे लमित्यादि पंचपूजां कुर्यात्। ॐ ककाररूपिणी ॐ ककाररूपा कल्याणी कल्याणगुणशालिनी कल्याणशैलनिलया कमनीया कलावती कमलाक्षी कल्मषग्नि करुणामृतसागरा कदम्बकानना वासा कदम्बकुसुमप्रिया कन्दर्पविद्या कन्दर्पजनकापाङ्गवीक्षणा कर्पूरवीटी सौरभ्य कल्लोलितककुप्तटा कलिदोषहरा कञ्जलोचना कम्रविग्रहा कर्मादिसाक्षिणी कारयित्री कर्मफलप्रदा एकाररूपा चेकाक्षरी एकानेकाक्षराकृतिः एतत्तदित्यनिर्देश्या चैकानन्दचिदाकृतिः एवमित्यागमाबोध्या चैकभक्तिमदर्चिता एकाग्रचित्तनिर्ध्याता चैषणारहिता धृता एला सुगन्धिचिकुरा चैनः कूटविनाशिनी एकभोगा चैकरसा चैकैश्वर्यप्रदायिनी एकातपत्रसाम्राज्यप्रदा चैकान्तपूजिता एधमानप्रभा चैज धनेजदगजगदीश्वरी एकवीरादिसंसेव्या चैकप्राभवशालिनी ईकाररूपा चेशित्री
चेप्सितार्थप्रदायिनी ईदृगित्यविनिर्देश्य चेश्वरत्वविधायिनी ईशानादिब्रह्ममयी चेशित्वाद्यष्टसिद्धिदा ईक्षित्रीक्षणसृष्टाण्ड कोटिरीश्वरवल्लभा ईडिता चेश्वरार्धांग शरीरेशाधिदेवता ईश्वरप्रेरणकरी चेशताण्डवसाक्षिणी ईश्वरोत्सङ्गनिलया चेतिबाधाविनाशिनी ईहा विरहिता चेश शक्तिरीशस्मितानना लकाररूपा ललिता लक्ष्मीवाणी निषेविता लाकिनी ललनारूपा लसद्दाडिमपाटला ललन्तिका लसत्फला ललाटनयनार्चिता लक्षणोज्ज्वलदिव्याङ्गी लक्ष्यकोट्यण्डनायिका लक्ष्यार्था लक्षणागम्या लब्धकामा लतातनुः ललामराजदलिका लम्बिमुक्ता लताञ्चिता लम्बोदरप्रसूर्लभ्या लज्जाढ्या लयवर्जिता ह्रीङ्काररूपा ह्रीङ्कारनिलया ह्रीं पदप्रिया ह्रीङ्कारबीजा ह्रीङ्कार मन्त्रा ह्रीङ्कारलक्षणा ह्रीङ्कारजपसुप्रीता ह्रीं मति ह्रीं विभूषणा ह्रीं शीला ह्रीं पदाराध्या ह्रीं गर्भा ह्रीं पदाभिधा ह्रींकारवाच्या ह्रींकार पूज्या ह्रींकारपीठिका ह्रींकारवेद्या ह्रींकार चिन्त्या ह्रीं ह्रीं शरीरिणी हकाररूपा हलधृत् पूजिता हरिणेक्षणा हरप्रिया हराराध्या हरिब्रह्मेन्द्रवन्दिता हयारूढा सेविताङ्घ्रि हयमेधसमर्जिता हर्यक्षवाहना हंसो वाहना हतदानवा हत्यादिपापशमनी हरिदश्वादिसेविता हस्तिकुम्भोत्तुङ्गकुचा हस्तिकृत्तिप्रियाङ्गना हरिद्रा कुङ्कुमादिग्धा हर्यश्वाद्यमरार्चिता हरिकेशसखीहादिविद्या हालामदालसा सकाररूपा सर्वज्ञा सर्वेशी सर्वमङ्गला सर्वकर्त्री सर्वभर्त्री सर्वहन्त्री सनातनी सर्वानवद्या सर्वाङ्गसुन्दरी सर्वसाक्षिणी सर्वात्मिका सर्वसौख्यदात्री सर्वविमोहिनी सर्वाधारा सर्वगता सर्वावगुणवर्जिता सर्वारुणा सर्वमाता सर्वाभरणभूषिता ककारार्था कालहन्त्री कामेशी कामितार्थदा कामसञ्जीवनी कल्या कठिनस्तनमण्डला करभोरुः कलानाथो मुखी कचजिताम्बुदा कटाक्षस्यन्ति करुणा कपाली प्राणनायिका कारुण्यविग्रहा कान्ता कान्तिधूतजपाबलिः कलालापाकम्बुकण्ठी करनिर्जितपल्लवा कल्पवल्ली समभुजा कस्तूरी तिलकाञ्चिता हकारार्था हंसगतिर्हाटकाभरणोज्ज्वला हारहारिकुचा भोगा हाकिनी हल्यवर्जिता हरित्पतिसमाराध्या हठात्कारहतासुरा हर्षप्रदा हविर्भोक्त्री
हार्दसन्तमसापः हल्लीशलास्य सन्तुष्टा हंसमन्त्रार्थरूपिणी हानोपादाननिर्मुक्ता हर्षिणी हरिसोदरी हा हा हू हू मुखस्तुत्या हानिवृद्धिविवर्जिता हय्यङ्गवीनहृदया हरिगोपारुणांशुका लकाराख्यालता पूज्या लयस्थित्युद्भवेश्वरी लास्यदर्शनसन्तुष्टा लाभालाभविवर्जिता लङ्घ्येतराज्ञा लावण्यशालिनी लघुसिद्धिदा लाक्षारससवर्णाभा लक्ष्मणाग्रजपूजिता लभ्येतरा लब्धभक्ति सुलभा लाङ्गलायुधा लग्नचामरहस्तश्री शारदा परिबीजिता लज्जापदसमाराध्या लम्पटालकुलेश्वरी लब्धमाना लब्धरसा लब्धसम्पत्समुन्नतिः ह्रीङ्कारिणी च ह्रीङ्कारी ह्रीं मध्या ह्रीं शिखामणिः ह्रीङ्कारकुण्डाग्निशिखा ह्रीङ्कारशशिचन्द्रिका ह्रीङ्कारभास्कररुचिः ह्रीङ्काराम्भोधचञ्चला ह्रीङ्कारकन्दाङ्कुरिका ह्रीङ्कारैकपरायणा ह्रीङ्कारदीर्घिका हंसी ह्रीङ्कारोद्यानकेकिनी ह्रीङ्कारारण्यहरिणी ह्रीङ्कारावालवल्लरी ह्रीङ्कारपञ्जरशुकी ह्रीङ्काराङ्गणदीपिका ह्रीङ्कारगन्धरासिंही ह्रीङ्काराम्भोजभृङ्गिका ह्रीङ्कारसुमनोमाध्वी ह्रीङ्कारतरुमञ्जरी सकाराख्या समरसा सकलागमसंस्तुता सर्ववेदान्ततात्पर्य भूमिः सदसदाश्रया सकला सच्चिदानन्दा साध्वी सद्गतिदायिनी सनकादिमुनिध्येया सदाशिवकुटुम्बिनी सकलाधिष्ठानरूपा सत्वरूपा समाकृतिः सर्वप्रपञ्चनिर्मात्री समानाधिकवर्जिता सर्वोत्तुङ्गा सङ्गहीना सगुणा सकलेष्टदा ककारिणी काव्यलोला कामेश्वरमनोहरा कामेश्वरप्राणनाडी कामेशोत्सङ्गवासिनी कामेश्वरालिङ्गिताङ्गी कामेश्वरसुखप्रदा कामेश्वरप्रणयिनी कामेश्वरविलासिनी कामेश्वरतपःसिद्धिः कामेश्वरमनप्रिया कामेश्वरप्राणनाथा कामेश्वरविमोहिनी कामेश्वरब्रह्मविद्या कामेश्वरगृहेश्वरी कामेश्वराह्लादकरी कामेश्वरमहेश्वरी कामेश्वरी कामकोटिनिलया काङ्क्षितार्थदा लकारिणी लब्धरूपा लब्धधीर्लब्धवाञ्छिता लब्धपापमनोदूरा लब्धाहङ्कारदुर्गमा लब्धशक्तिर्लब्धदेहा लब्धैश्वर्यसमुन्नतिः लब्धवृद्धिर्लब्धलीला लब्धयौवनशालिनी लब्धातिशयसर्वाङ्गसौन्दर्या लब्धविभ्रमा लब्धरागा लब्धपतिर्लब्धनानागमस्थितिः लब्धभोगा लब्धसुखा लब्धहर्षाभिपूरिता
ह्रीङ्कारमूर्तिर्ह्रीङ्कार सौधशृङ्गकपोतिका ह्रीङ्कारदुग्धाब्धिसुधा ह्रीङ्कारकमलेन्दिरा ह्रीङ्कारमणिदीपार्चिर्ह्रीङ्कारतरुशारिका ह्रीङ्कारपेटकमणिर्ह्रीङ्कारादर्शबिम्बिता ह्रीङ्कारकोशाशिलता ह्रीङ्कारास्थाननर्तकी ह्रीङ्कारशुक्तिका मुक्ता मणिर्ह्रीङ्कारबोधिता ह्रीङ्कारमयसौवर्णस्तम्भ विद्रुमपुत्रिका ह्रीङ्कारवेदोपनिषत् ह्रीङ्काराध्वरदक्षिणा ह्रीङ्कारानन्दनाराम नवकल्पकवल्लरी ह्रीङ्कारहिमवद्गङ्गा ह्रीङ्कारार्णवकौस्तुभा ह्रीङ्कारमन्त्रसर्वस्वा ह्रीङ्कारपरसौख्यदा। श्रीहयग्रीवोवाच इत्येवं ते मयाख्यातं देव्या नाम शतत्रयम् रहस्यादिरहस्यत्वात् गोपनीयं महामुने शिववर्णानि नामानि श्रीदेवी कथितानि सत्यक्षराणि शक्त्यक्षराणि नामानि कामेश कथितानि च उभयाक्षरनामानि युवाभ्यां कथितानि वै तदन्यैर्ग्रथितं स्तोत्र मे तस्य सदृशं किमु नानेन सदृशं स्तोत्रं श्रीदेवी प्रीतिदायकं लोकत्रयेऽपि कल्याणं सम्भवेन्नात्र संशयः। सूतोवाच इति हयमुखगीतं स्तोत्रराजं निशम्य प्रगलितकलुषो भूच्चित्तपर्याप्तिमेत्य निजगुरुमथ नत्वा कुम्भजन्मा तदुक्तं पुनरधिकरहस्यं ज्ञातुमेवं जगाद। अगस्त्योवाच अश्वानन महाभाग रहस्यमपि मे वद शिववर्णानि कान्यत्र शक्तिवर्णानि कानि उभयोरपि वर्णानि कानि मे वद देशिक। सूतोवाच इति पृष्टः कुम्भजेन हयग्रीवो वदत्पुनः तव गोप्यं किमस्तीह साक्षादम्बा कटाक्षतः इदं त्वतिरहस्यं ते वक्ष्यामि शृणु कुम्भज एतद्विज्ञानमात्रेण श्रीविद्या सिद्धिदा भवेत् कत्रयं हद्वयं चैव शैवो भागः प्रकीर्तितः शक्त्यक्षराणि शेषाणि ह्रीङ्कार उभयात्मकः एवं विभागमज्ञात्वा श्रीविद्या जपशालिनः न तेषां सिद्धिदा विद्या कल्पकोटिशतैरपि। चतुर्भिः शिवचक्रैश्च शक्तिचक्रैश्च पञ्चभिः नवचक्रैस्तु संसिद्धं श्रीचक्रं शिवयोर्वपुः त्रिकोणमष्टकोणं च दशकोणद्वयं तथा चतुर्दशारं चैतानि शक्तिचक्राणि पञ्च वै बिन्दुश्चाष्टदलं पद्मं षोडशपत्रकं चतुरस्रं च चत्वारि शिवचक्राण्यनुक्रमात् त्रिकोणे बैन्दवं श्लिष्टमष्टारेष्टदलाम्बुजं दशारयोः षोडशारं भूपुरं भुवनाश्रगे शैवानामपि शाक्तानां चक्राणां च परस्परम् अविनाभावसम्बन्धं यो जानाति स चक्रविद् त्रिकोणरूपिणी शक्तिर्बिन्दुरूपः शिवस्मृतः अविनाभावसम्बन्धः तस्माद्बिन्दुत्रिकोणयोः एवं विभागमज्ञात्वा
श्रीचक्रं यः समर्चयेत् न तत्फलमवाप्नोति ललिताम्बा न तुष्यति। ये च जानन्ति लोकेऽस्मिन् श्रीविद्याचक्रवेदिनः सामान्यवेदिनस्ते वै विशेषज्ञोऽति दुर्लभः। स्वयं विद्याविशेषज्ञो विशेषज्ञं समर्चयेत् तस्मै देयं ततो ग्राह्यं श्रीविद्याचक्रवेदिना अन्धन्तमः प्रविशन्ति ये ह्यविद्यामुपासते। इति श्रुतिरपाहयिता न विद्योपासकान् पुनः विद्यानुपासकानेव निन्दत्यारुणिकी श्रुतिः। अश्रितासश्रितासश्च यज्वानो येऽप्ययज्वनः स्वर्यन्तो नानपेक्षन्त इन्द्रमग्निं च ये विदुः। सिकता इव संयान्ति रश्मिभिः समुदीरिताः अस्माल्लोकादमुष्माच्चेत्याह चारण्यकी श्रुतिः। यस्य नो पश्चिमं जन्म यदि वा शङ्करस्वयं तेनैव लभ्यते विद्या श्रीमत्पञ्चदशाक्षरी। इति तन्त्रेषु बहुधा विद्याया महिमोच्यते मोक्षैकहेतुविद्या तु श्रीविद्यैव न संशयः। न शिल्पादिज्ञानयुक्ते विद्वच्छब्दः प्रयुज्यते मोक्षैकहेतुविद्या सा श्रीविद्यैव न संशयः। तस्माद्विद्याद्विदेवात्र विद्वान् विद्वानितीर्यते स्वयं विद्याविशेषज्ञो विद्यामाहात्म्यवेद्यपि। विद्याविदं नार्चयेच्चेत् को वा तं पूजयेज्जनः प्रसङ्गादेतदुक्तं ते प्रकृतं शृणु कुम्भज। यः कीर्तयेत् सकृद्भक्त्या दिव्यं नाम्नां शतत्रयं तस्य पुण्यफलं वक्ष्ये विस्तरेण घटोद्भव। रहस्यनाम साहस्र पाठे यत्फलमीरितं तत्कोटिकोटिगुणितमेकनाम जपाद् भवेत्। कामेश्वराभ्यां तदिदं कृतं नाम शतत्रयं नान्येन तुलयेदेतत् स्तोत्रेणान्यकृतेन तु। श्रियः परम्परा यस्य भाविनी तु उत्तरोत्तरम् तेनैव लभ्यते नाम्नां त्रिशती सर्वकामदा। अस्या नाम्नां त्रिशत्यास्तु महिमा केन वर्ण्यते या स्वयं शिवयोर्वक्त्र पद्म्याभ्यां परिनिश्रिता। नित्या षोडशिकारूपान् विप्रानादौ तु भोजयेत् अभ्यक्तान् गन्धतैलेन स्नातानुष्णेन वारिणा। अभ्यर्च्य वस्त्रगन्धाद्यै कामेश्वर्यादिनामभिः सुपापूपैः शर्कराद्यैः पायसैः फलसंयुतैः विद्याविदो विशेषेण भोजयेत् षोडशद्विजान्। एवं नित्यबलिं कुर्यादादौ ब्राह्मणभोजने पश्चात् त्रिशत्या नाम्ना तु ब्राह्मणान् क्रमशोऽर्चयेत्। तैलाभ्यङ्गादिकं दद्यात् विभवे सति भक्तितः। शुक्लप्रतिपदारभ्य पौर्णमास्यावधिक्रमात् दिवसे दिवसे विप्रा भोज्या 20 संख्यया। दशभिः पञ्चभिर्वापि त्रिभिरेकेन वा दिनैः 60-60 विप्रान् भोजयेत् 300 क्रमात्। एवं यः कुरुते भक्त्या जन्म मध्ये सकृन्नरः तस्यैव सफलं जन्म मुक्तिस्तस्य करे स्थिता।
रहस्य नाम साहस्रैरर्चनेऽप्येवमेव हि आदौ नित्यबलिं कुर्यात् पश्चात् ब्राह्मणभोजनम् रहस्य नाम साहस्र महिमा यो मयोदितः सशीकराणुरत्रैघ नाम्नो महिमबारिधे वाग्देवी रचिते नाम साहस्रे यद्यदीरिदं तत्तत्फलमवाप्नोति नाम्नोऽप्येकस्य कीर्तनात् एतदन्यैर्जपैः स्तोत्रैरर्चनैर्यत्फलं भवेत् तत्फलं कोटिगुणितं भवेन्नाम शतत्रयात् रहस्य नाम साहस्र कोट्यावृत्यास्तु यत्फलं तद्भवेत् कोटिगुणितं नाम त्रिशतकीर्तनात् वाग्देवी रचिते स्तोत्रे तादृशो महिमा यदि साक्षात् कामेश कामेशी कृतेऽस्मिन् गृह्यतामिति सकृत्सङ्कीर्तनादेव नाम्नामस्मिन् शतत्रये भवेच्चित्तस्य पर्याप्तिर्नूनमन्यानपेक्षिणी न ज्ञातव्यमितोऽप्यन्यन् न जप्तव्यं च कुम्भज यदसाध्यतमं कार्यं तत्तदर्थमिदं जपेत् तत्तत्सिद्धिमवाप्नोति पश्चात् कार्यं परीक्षयेत् ये ये प्रयोगास्तन्त्रेषु तैस्तैर्यत्साध्यते ध्रुवम् तत्सर्वं सिद्ध्यति क्षिप्रं नाम त्रिशतकीर्तनात् आयुष्करं पुष्टिकरं पुत्रदं वश्यकारकं विद्याप्रदं कीर्तिकरं सुखवित्वप्रदायकं सर्वसम्पत्प्रदं सर्वभोगदं सर्वसौख्यदं सर्वाभीष्टप्रदं चैव देवी नाम शतत्रयम् एतज्जपपरो भूयान्नान्यदिच्छेत् कदाचन एतत्कीर्तनसन्तुष्टा श्रीदेवी ललिताम्बिका भक्तस्य यद्यदिष्टं स्यात् तत्तत्पूरयते ध्रुवम् तस्मात् कुम्भोद्भवमुने कीर्तयत्वमिदं सदा अपरं किञ्चिदपि ते बोद्धव्यं नावशिष्यते इति ते कथितं स्तोत्रं ललिता प्रीतिदायकं नाविद्यावेदिने ब्रूयान्ना भक्ताय कदाचन न शठाय न दुष्टाय नाविश्वासाय कर्हिचित् यो ब्रूयात् त्रिशतीं नाम्नां तस्यानर्थो महान् भवेत् इत्याज्ञा शाङ्करी प्रोक्ता तस्मात् गोप्यमिदं त्वया ललिता प्रेरितेनैव मयोक्तं स्तोत्रमुत्तमम् रहस्य नाम साहस्रा दति गोप्यमिदं मुने एवमुक्त्वा हयग्रीवः कुम्भजं तापसोत्तमम् स्तोत्रेणानेन ललितां स्तुत्वा त्रिपुरसुन्दरीम् आनन्दलहरीमग्न मानसः समवर्तत इति श्रीब्रह्माण्डपुराणे श्रीहयग्रीवागस्त्यसंवादे श्रीललितोपाख्याने स्तोत्रखण्डे श्रीललिताम्बा त्रिशती स्तोत्ररत्नं सर्वसम्पूर्तिकरं सम्पूर्णं शुभं भवतु तमां हरिः ॐ श्रीगुरुभ्यो नमः।